श्रीमान् वेंकटनाथार्य कवितार्कियकेसरी वेदांताचार्यवर्यो मे सन्निधत्तां सदा हृदि पद्मावते स्तुतिपदेन विपच्यमानं पश्यन्तु ह्यः प्रवदनप्रवणा महान्तः मद्वाक्यसम्बलितमप्यजहत्स्वभावं मान्यं यतीश्वरमहानससम्प्रदायं पद्मावते स्तुतिपदेन विपच्यमानं पश्यन्तु ह्यः प्रवदनप्रवणा महान्तः मद्वाक्यसम्बलितमप्यजहत्स्वभावं मान्यं यतीश्वरमहानससम्प्रदायं नित्यं श्रियावसुधया च निषेव्यमाणं निर्व्याजनिर्भरदयाभरितं विभाति वेदान्तवेद्यमिह वेगवते समीपे दीपप्रकाश इति दैवतमद्वितीयं दीपस्त्वमेव जगतां दयितारुचिस्ते दीर्घं तमः प्रतिनिवर्त्यमिदं युवाभ्यां स्तव्यं स्तव प्रियमदः शरणोक्तिवश्यं स्तोतुं भवन्तमभिवाञ्छति जन्तुरेषः पद्माकरादुपगता परिषस्वजे त्वां वेगासरिद्विहरणा कलशाद्धिकन्या आहुस्तदा प्रभृतिदीपसमावभासम् आजानतो मरगतप्रतिमं बपुस्ते स्वामिन् गभीरसुभगं श्रमहारिपुंसां माधुर्यरम्यमनघं मणिभङ्गदृश्यं वेगान्तरे वितनुते प्रतिबिम्बशोभां लक्ष्मीसरस्सरसिजाश्रयमङ्गकन्ते आविश्य धारयसि विश्वममुष्ययन्ता शेषीशियः पतिरशेषतनुर्निदानम् इत्यादिलक्षणगणैर्पुरुषोत्तमं त्वां जानाति यो जगति सर्वविदेशगीतः विश्वं शुभाश्रयवदीश वपुस्त्वदीयं सर्वागिरस्त्वयि पतन्ति ततोऽसि सर्वः सर्वे च वेदविधयस्त्वदनुग्रहार्थाः सर्वाधिकस्त्वमिति तत्त्वविदस्तदाहुः ज्ञानं बलं नियमनक्षमताथ वीर्यं शक्तिश्च तेज इति ते गुणषड्गमाद्यं सर्वातिशायिनि हिमोपवनेश यस्मिन् अन्तर्गतो जगदिव त्वयि सद्गुणौघः दीपावभासतयजा विधिपूर्वमेतत् विश्वं विधाय निगमानपि दत्तवन्तं शिष्यायिताः शरणयन्ति मुमुक्षवस्त्वाम् आद्यं गुरुं गुरुपरम्परयाधिगम्यं सत्तास्थितिप्रयतनप्रमुखैरुपात्तं स्वार्थं सदैव भवता स्वयमेव विश्वं दीपप्रकाश तदिह त्वदवाप्तये त्वाम् अव्याजसिद्धमनपायमुपायमाहुः भोग्यं मुकुन्दगुणभेदमचेतनेषु भोक्तृत्वमात्मसु निवेश्य निजेच्छयैव पाञ्चालिकाशुकविभूषणभोगदायि सम्राडिवात्मसमया सामोदसे त्वं त्वां मातरं च पितरं सहजं निवासं सन्तः समेत्य शरणं सुहृदं गतिं च निःसेमनित्यनिरवद्य सुखप्रकाशं दीपप्रकाशसविभूतिगुणं विशन्ति जन्तोरमुष्य जनने विदिशम्भुदृष्टौ रागादिनेव रजसा तमसा च योगः द्वैपायनप्रभृतयस्त्वदपेक्षितानां सत्त्वं विमुक्तिनियतं भवतीत्युशन्ति कर्मस्वनादिविषमेषु समोदयाळुः स्वेनैव कृत्तमपदेशमवेक्षमाणः स्वप्राप्तये तनुभृतां त्वरसे मुकुन्द स्वाभाविकं तव सुहृत्वमिदं गृह्णन्ति निद्रायितान्निगमवर्त्मनि पारदर्शि प्रस्थानशक्तिसहितान् प्रतिबोध्य जन्तून् जीर्णस्तनन्धय जडान्धमुखानि वास्मान् नेतुं मुकुन्दयतसे दयया सह त्वं भक्तिप्रपत्तिरथवा भगवंस्तदुक्तिः तन्निष्ठसंश्रव इति विकल्प्यमानं यत्किञ्चिदेकमुपपादयता त्वयैव त्रातास्तरन्त्यवसरे भविनो भवाब्धिं नानाविधैरकपटैरजहत्स्वभावैः
अप्राकृतैर्निजविहारवशेन सिद्धैः आत्मीयरक्षणविपक्षविनाशनार्थैः संस्थापयस्य नघजन्मभिराद्यधर्मं निम्नोन्नतानि निखिलानि पदानि गाढं मज्जन्ति ते महिमसागरशीकरेषु निरन्ध्रमाश्रयसि नीचजनांस्तथापि शीलेन हन्त शिशिरोपवनेश्वरत्वं काशीविकान्धकशरासनबाणगङ्गा सम्भूतिनामकृतीव संवदनाद्युतन्तैः सोक्त्यम्बरीषभृगुशापमुखैश्च शम्भुं त्वन्निघ्नमीक्षितवतामिह कः शरण्यः क्वासौ विभुः क्व वयम् इत्युपसत्ति भीतानि जन्तून् क्षणात् त्वदनुवर्तिषि योग्ययन्ति सम्प्राप्त सद्गुरुतरोः समये दयाळोः आत्मावधिर्भवति संस्कृतिरेक्षणन्ते योग्यं यमैश्च निमयश्च निजाय चित्तं सन्तोजितासनतया स्ववसा सुवर्गाः प्रत्याहृतेन्द्रियगणा स्थिरधारणास्त्वां ध्यात्वा समाधिवलेन विलोकयन्ति पद्माभिरामवदक्षिणपाणिपादं दिव्यायुधाभरणमाल्यविलेपनं त्वां योगेन नाथशुभमाश्रयमात्मवन्तः सालम्बनेन परिचिन्त्य न यान्ति तृप्तिं मानातिलङ्घि सुखभोगमहाम्बुरासौ मग्नास्त्रीसीमरहिते भवतः स्वरूपे तापत्रयेण विगतिं न भजन्ति सन्तः संसारघर्मजनितेन समाधिमन्तः धीसंस्कृतान् विदधतामिह कर्मभेदान् शुद्धं जिते मनसि चिन्तयतां स्वमेकं त्वत्कर्मसक्तमनसामपि चापरेषां सूते फलान्यभिमतानि भवान् प्रसन्नः उद्बाहुभावमपहाय यथैव खर्वः प्रांशं फलं समभियाचति योगि चिन्त्या एवं सुदुष्करमुपाय गणं विहाय स्थाने निवेशयति तस्य विचक्षणस्त्वां नित्यालसार्हमभयं निरपेक्षमन्यैः विश्वाधिकारमखिलाभिमतप्रसूतिं शिक्षाविशेषसुभगं व्यवसायसिद्धाः सत्कुर्वते त्वयि मुकुन्द षडङ्गयोगं त्वत्प्रातिकूल्यविमुखाः स्फुरदानुकूल्याः कृत्वा पुनः कृपणतां विगतातिशङ्काः स्वामिन् भव स्वयमुपाययितीरयन्तः त्वय्यर्पयन्ति निजभारमपारशक्तौ अर्थान्तरेषु विमुखानधिकारहानेः श्रद्धाधरामुस्त्वदनुभूतिविलम्बभीतानि दीपप्रकाशलभसे सुचिरात्कृतिः न्यस्तात्मनस्तव पदे निभृतान् प्रपन्नान् मन्त्रैरनुश्रवमुखेष्वधुगम्यमानैः स्वाधिक्रियासमुचितैर्यदि वान्यवाक्यैः नाथ त्वदीयचरणौ शरणं गतानां नैवायुतायुतकलाप्यपरैरवाप्या तत्ता प्रजा जनकवत्तव देशिकेन्द्रैः पत्याभिनन्द्य भवता परिणीयमानाः मध्ये सतां महितभोगविशेषसिद्ध्यै माङ्गल्यसूत्रमिव बिभ्रति किङ्करत्वं दिव्ये पदे नियतकिङ्करताधिराज्यं दातुं त्वदीयदयया विहिताभिषेकाः आदेहपादमनघाः परिचर्यया ते युञ्जानचिन्त्य युवराजपदं भजन्ति त्वां पाञ्चरात्रिगनयेन पृथग्विधेन वैघानसेन च पथा नियताधिकाराः संज्ञाविशेषनियमेन समर्चयन्तः प्रत्यानयन्ति फलवन्ति दिनानि धन्याः वर्णाश्रमादिनियतक्रमसूत्रबद्धा भक्त्या यथार्यविनिवेशितपत्रपुष्पा मालेवकालविहिता हृदयङ्गमाः त्वाम् आमोदयत्यनुपरागधियां सपर्या ब्रह्मागिरीश इतरेऽप्यमराययेते निर्धूयतान् निरयतुल्यफलप्रसूतीन् प्राप्तुं तवैव पदपद्मयुगं प्रतीताः पातिव्रतीं त्वयि वहन्ति परावरज्ञाः नाथ त्वदिष्टविनियोगविशेषसिद्धं शेषत्वसारमनपेक्ष्य गुणज्ञाः भक्तेषु ते वरगुणार्णवपारतन्त्र्यात् दास्यं भजन्ति विपणिव्यवहारयोग्यं
सद्भिस्त्वदेकशरणैर्नियतं सनाथाः सर्पादिवत्वदपराधिषु दूरयाताः धीरास्त्रिणीगतविरिञ्चि पुरन्दराद्याः कालं क्षिपन्ति भगवन् करुणैरवन्ध्यैः वागादिकं मनसि तत्त्ववने च दीवे भूतेष्वयं पुनरसौ त्वयितैः समेति साधारणोत्क्रमणकर्म समाश्रितानां यन्त्रामुकुन्द भवदैव यथार्यमादेः सव्यान्ययोरयनयोर्निशिवासरे वा सङ्कल्पितायुरवधीन् सपदि प्रपन्नान् हार्दस्वयं निजपदे विनिवेशयिष्यन् नाडीं प्रवेशयिनाथ सदाधिकां त्वम् अर्चद्दिनं विशतपक्ष उदक्प्रयाणं संवत्सरो मरुदशीतकरस्य शाङ्कः सौदामने जलपतिर्बलजित् प्रजेश इत्यादि वायिकसखो नयसि स्वकीयान् त्वच्छेषवृत्त्यनुगुणैर्महितैर्गुणौघैः आविर्भवत्ययुतसिद्धनिजस्वरूपे त्वल्लक्षणेषु नियतेष्व विभोगमात्रे साम्यं भजन्ति परमं भवता विमुक्ताः इत्थं त्वदेकशरणैरनघैरवाप्ये त्वत्किङ्करत्वविभवे स्पृहया पराध्यन् आत्मा ममेति भगवन् भवतैव गीतान् प्राचो निरीक्ष्य भरणीयैह त्वयाहं पद्मामही प्रभृतिभिः परिभुक्तभूम्नः काहानिरत्र मयि भोक्तरिते भवत्री दूष्येत् किमङ्घ्रितटिनी तव देव सेव्या दुर्वारतर्षचवलेन शुनावलीढा सत्त्वानिनाथ विविधान् अभिसञ्जिघृक्षोः संसारनाट्यरसिकस्य तवास्तु तृप्त्यै प्रत्यक्पराङ्मुखमतेर्समीक्ष्य गत्तुः प्राचीनसज्जनविडम्बनभूमिका मे कर्तव्यमित्यनुकलं कलयाम्यकृत्यं स्वामिन्नकृत्यमिति कृत्यमपि त्यजामि अन्यद्व्यतिक्रमणजातमनन्तमित्थं स्थाने दया भवतु ते मयि सार्वभौमी यं पूर्वमाश्रितजनेषु भवान् यथावत् धर्मं परं प्रणिजगौ स्वयमानृशंस्यं संस्मारितत्वमसि तस्य शरण्यभावात् नाथ त्वदात्तसमयाननुमादशार्थं त्राणं भवेत् सकृत्युक्तिसमुद्यतानां तैस्तैरसह्यवृजिनैरुदरं भरिस्ते सत्यापिता शतमगात्मज शङ्करादौ नाथ क्षमा न खलु जन्तुषु मद्विवर्जं कर्मादिषु त्रिषु कथां कथमप्यजानन् कामादि मे दुरतया कलुषप्रवृत्तिः साकेतसम्भवचराचर जन्तुनीत्या वीक्ष्य प्रभो विषयवासितयाप्यहन्ते ब्रह्माण्डलक्षशतकोटिगणाननन्तानि एकक्षणे विपरिवर्त्य विलज्जमानां मत्वा पराशिमथने मधुदर्पहन्त्रीं शक्तिं नियुङ्क्षशरणागतवत्सलत्वम् आस्तां प्रपत्रिह देशिकसाक्षिका मे सिद्धा तदुक्तिरनघात् तदवेक्षितार्था न्यस्तस्य पूर्वनिपुणैस्त्वयिनन्विदानीं पूर्णे मुकुन्द पुनरुक्त उपाय एषः आस्तां प्रपत्तिरिह देशिकसाक्षिका मे सिद्धा तदुक्तिरनघात् तदवेक्षितार्था न्यस्तस्य पूर्वनिपुणैस्त्वयिनन्विदानीं पूर्णे मुकुन्द पुनरुक्त उपाय एषः यद्वामुदर्थपरिचिन्तनया तवालं संज्ञां प्रपन्न इति साहसिको बिभर्मि एवं स्थिते त्वदपवादनिवृत्तये मां पात्रीकुरुष्व भगवन् भवतः कृपायाः त्यागे गुणेश शरणागतसंज्ञिनो मे स्त्यानागसोऽपि सासैव परिग्रहेव किन्नाम कुत्र भवतीति कृपादिभिस्ते गूढं निरूपय गुणेतरतारतम्यं स्वामी दयाजलनिधिर्मधुरक्षमावान् शीलाधिगर्षितवशुचिरत्युदारः एतानि हातुमनघो न किलार्हसि त्वं विख्यातिमन्ति बिरुदानि मया सहैव वेलाधनञ्जय रथादिषु वाचिकैः स्वैः आघोषिताम् अखिलजन्तुशरण्यतान्ते जानन्दशानन शतादधिकागसोऽपि पश्यामि दत्तमभयं स्वगते त्वया मे रक्ष त्वया तव भरोस्नामित्यपूर्वान्
वर्णानिमान् हृदयानपि वाचयित्वा मद्दोषनिर्जितगुणो महर्षि समक्षं मा भूस्त्वदन्यैव मोघपरिश्रमस्त्वं मुख्यं च यत्प्रवदनं स्वयमेव साध्यं दातव्यमीश कृपया तदपि त्वयैव तन्मे भवच्चरणसङ्गवतीमवस्थां पश्यन्नुपायफलयोरुचितं विधेयाः अल्पास्थिरैरसुकरैरसुखावसानैः दुःखान्वितैरनुचितैरभिमानमूलैः प्रत्यक्परागनुभवैः परिघोर्नितं मां त्वय्येव नाथचरितार्थय निर्विविक्षुम् तत्तावबोधशमितप्रतिकूलवृत्तिं कैङ्कर्यलब्धकरणत्रयसामरस्यं कृत्वा त्वदन्यविमुखं कृपया स्वयं मां स्फातिं दिशो प्रतिलभस्व जगज्जनन्याः इत्थं स्तुतिप्रभृतयो यदि सम्पदास्युः यद्वापराधपदवीष्वभिसंविशन्ति स्तोकानुकूल्यगणिकावशवर्तिनस्ते प्रीतिक्षमः प्रसरयोरहमस्मि लक्ष्यं स्नेहोपपन्नविषयस्वजा विशेषात् भूयः समिश्रशवनें भुवि वेङ्कटेशः दिव्यां स्तुतिं निरममीत सदां नियोगात् दीपप्रकाशशरणागतिदीपिकाख्यां स्नेहोपपन्नविषयस्वदशा विशेषात् भूयस्तमिश्रजमनीं भुवि वेङ्कटेशः दिव्यां स्तुतिं निरममीत सदां नियोगात् दीपप्रकाशशरणागतिदीपिकाख्याम् एतां दीपप्रकाशस्तुतिमिह रुचिराम् इत्थमभ्यस्यमानः सम्यक् दृष्टा शरण्यप्रभृतिनिगदितं न्यासविद्याख्यतत्त्वं प्रत्यासीदद्विमुक्तानुभवबलसमुद्भेदलब्ध्या कृतार्थः प्राप्ते पिण्डस्य भेदे परिणमति परब्रह्मसब्रह्मचारी कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः इति श्रीकवितार्किकसिंह सर्वतन्त्रस्वतन्त्र वेदान्ताचार्यकृतिषु शरणागतिदीपिका समाप्ता।